ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डव न ह्यः सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानमवसादयेत आत्मैव ह्यात्मनो बन्धुः आत्मैव पुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तयेत आत्मैव शत्रुवत् यदात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तामानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त उच्यते योगी समलोष्टाश्मकाञ्चनः सुरहन्मित्रारुदासीन मध्यस्थद्वेषबन्धुषु साधुषु च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीसद महात्मानं रहसि स्थितः एकाकीतचित्तात्मा निराशीरपरिग्रहः शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्युतं नातिनीचं चैलाजिनकुशोत्तरं तथैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियाः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समङ्गाय शिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं तिरश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते सिद्धः मनस्संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थानमधिगच्छति नात्यश्नतस्तु योगोस्तु न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगी योगो भवति दुःखः यदा विनियतं चित्तमात्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त उच्यते यथा दीपो निवातस्थो निङ्गते सोमुपास्मृता योगिनो यत चित्तस्य युञ्जुतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिगायमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चरति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोगवियोगं योगसंज्ञितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पप्रभवान् कामां त्यक्त्वा सर्वान् निषेधः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैरुपरमेत् बुद्ध्या धृतगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततोस्ततो नियम्ये तदात्मन्येव वशन्नयेत् प्रशान्तमनसंह्येनं योगिनं सुखमुत्तमम् उपैति शान्तिरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शं मत्यन्तं सुखमश्नुते सर्वभूतस्थभात्मानं सर्वभूतानि चात्मनि ईक्षिते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्यान्न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते कत्वमासिदः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमेन सर्वत्र समं पश्यति योऽर्जुन सुखं वा इति वा दुःखं स योगी परमो मतः अर्जुनोवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हिम न कृष्ण परमाति बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनोदुर्निर्ग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंशयतात्मना योगो दुष्प्राप इति मे मतिः पश्चात्मना तु यदा शक्यो वाप्नुपायतः अर्जुनोवाच अयति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्णय गच्छति क्वचिन्नो भयविभ्रष्ट क्वचिन्नो भयविभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पति एतन्मे संशयं कृष्ण चेत्तुमर्यस्य शेषतः त्वदन्यः संशयस्यास्य चेत्तानुपपद्यते श्रीभगवानुवाच पार्थनैवेनामुत्र विनाशस्य विद्यते न कल्याण कृत्कश्चित् दुर्गतिं तात गच्छति पाप्य पुण्यकृतान् लोका दुषित्वा शाश्वती समाः शुचीनां श्रीमताङ्गे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमतां यदुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयस् संसिद्धो कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते
प्रयत्नाद्यतमानस्तु योगी संसिद्धकिल्बिषः अनेकजन्मसंसिद्धिस्ततो याति पराङ्गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ओं तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरये नमः हरये नमः हरये नमः।